अहं रुद्रे भर्वसुभिश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भापिपर्म्यहमिन्द्राग्नि अहमश्विनोभा अहं सोममाहनसं विपर्म्यहं वस्तारमुदभूषणं भगम् अहं महे तन्नो दुर्गे प्रचोदयात् ॐ रात्रिव्यह्यराजति पुरुत्रा देव्या अक्षभिः विश्व अतिश्रियोधिता ओर्वप्र अमर्त्यं मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेघां मयि प्रजां मयि दूर्यो भ्राजो दधातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। श्री गोदादेवताभ्यो नमः। सुतराभव उपमापेऽतिशक्तमः कृष्णं यक्तमस्तिता उषारणेव यातया उपतेगा इव करं कृणीष्व दुहितत्तिवः रात्रिस्थो मन्नजिगृषे ॐ शान्तिः भूयास्मिन्दः सदाः देवायज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यारुषयश्चये तस्माज्जज्ञात् सर्व उतः संभृतं वृषराज्यं पशुपुस्ताकुश्चक्रे वायुज्ञान आरण्यान् ग्राम्याश्चये तस्माज्जज्ञात् सर्व उतः ऋजः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुमकल्पयन् वेदाहमेतं पुरुषं महान्तं मानमुग्रमग्निं हुवेम परमात् सदस्तात् सनः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरिदात्यग्निः प्रज्ञौषिकमीक्ष्यो अध्वरेषु शनाश्च होतानुद्यत्सतत्सीं स्वाञ्छा आग्ने तनुपं विप्रजस्वास्मभ्यं जदो भगमाजजुस्व गोभर्जुष्टं हिशो निषक्तं तवेन्द्रविष्णोरनुदं च रेम नाकस्य पृष्ठमपि तुम्बसानो वैष्णवीं लोकइहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। కలశం కలశం ఇందాక అదే అదే చిన్న కలశం ఇందాక మీరు చేశారు కదా అభిషేకం అది దీనిలో వేసేసే చేతితో తీసుకుని వీడియో ఆన్లో మధ్య మధ్యలో స్కిప్ చేసి మళ్ళీ స్టార్ట్ చేయండి మాటలు రాకుండా ఇప్పుడు మళ్ళీ స్టార్ట్ చేయండి ఆపేసి ఓం मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेघां मयि प्रजां मयि दूर्यो भ्राजो दधातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। श्री गोदादेवताभ्यो नमः। नमस्ते अस्वायुखायानाथाय विष्णवे उभाभ्यां तते नमो बाहुभ्यां नवधन्वने परिके धन्वनो एति रस्मान् शरणक्तु विश्वतः अथो यदि शुभिस्तपारे अस्मन्निधेहितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्नि कालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे नमो मञ्जनेवानिजाय कक्षानां पतये नमो नमः। भुवन्तये वारिवस्पृतायोषधीनां पतये नमो नमः। उच्चैर्भोजाय कृन्दयते भक्तीनां पतये नमो नमः। कृत्स्न वीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः। ककुभाय
विशङ्गिनेस्तेन अमृतये नमो नमो निशङ्गिन ईशोभिमते चन्द्रशेखर पाहि जाग्रतश्च वो नमो चन्द्रशेखर नमस्ते चन्द्रशेखर यस्सभापतिभ्यश्च वो नमो नमस्कारस्ताय त्वमेव विद्वानमते हसवरि नान्यपन्था विद्यते जनाय प्रजापतिश्च विगर्भे अन्तः अजायमानो वक्जायते शेखराय सहस्राक्षाय च तथन्वने नमो गिरीशाय च विविष्टाय च नमो मीनुष्टमाय च नमो मध्यमाय च पगल्भाय च नमो निपुण्याय च बुद्धियाय च नमस्तोभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च हर्याय च नमस्तोभ्याय च वसान्याय च नमो वन्याय च कक्षाय च नमश्रताय च प्रतिष्ठपाय च नमः आशुषेनाय चाशुरथाय च नमः शूराय च रविन्दते च नमो वर्मिणे च वरुषिणे च नमो दृजनीतजानोन्जीवते इमागुं रुद्राय तपसे कपत्तिने श्रियद्वीराय प्रभरामहे मधुः अनेकात्मने नमः सात्विकाय नमः शुद्धविग्रहाय नमः शाश्वत